वायुः ॐ अग्ना विष्णु सजो समानस्तो वायवस्तो देवः पवित पवित आभ्यो नमो नमः। देवानां देवदेवेश देवः सर्वमहायने विष्णो प्रेताभ्यो नमो नमः। द्वासपुण्ड्राजनं कृत्वा ॐ अग्नस्य विष्णु इन्द्रस्य पशुपतेजसकायकाभ्यां सर्वं विष्णु प्रेताभ्यो नमो नमः। देवानां देवदेवेश देवः सर्वमहायने विष्णु प्रेताभ्यो नमो नमः। ॐ अग्नस्य विष्णु इन्द्रस्य पशुपतेजसकायकाभ्यां सर्वं विष्णु प्रेताभ्यो नमो नमः। देवानां देवदेवेश देवः सर्वमहाजने विष्णु प्रेताभ्यो नमो नमः। हरिः ओम हरिः ओम। श्रीराम लक्ष्मण सीता भद्र हनुमत्समेते नमो नमः। द्वादपुण्ड्रादिकं निक्षिप्य हरिः ओम। श्रीक्षां व्याख्यास्यामः। वर्णस्वरः मात्रा बलं सामर्थ्यं तानः इच्छुक्तासि ईक्षाध्याय सहनो यशः सहनो ब्रह्मवर्चसं अरातस्तदं पितृया उपनिषदं व्याख्यास्यामः।